त्रयमास्म हेतुत्वं शोकहर्षादेर्गतेभ्यो लोकसंश्रयात् शोकहर्षादयो लोके जायन्ताम् नाम लौकिकाः अलौकिकविभावत्वं प्राप्तेभ्यः काव्यसंश्रयात् सुखं संजायते तेभ्यः सर्वेभ्योऽपि इति काक्षति। लौकिकपदार्थाः इति व्यवहारः कदा भवति? यदा लोकपदार्थैः साकं रागरूपः वा द्वेषरूपः वा सम्बन्धः भवति तदा पदार्थाः लौकिकाः इति उच्यन्ते। रागः नाम आसक्ति, द्वेषः नाम निराकरणम्। एतत् वस्तु अयं पदार्थः मे अस्तु इति बुद्धिः रागः इत्युच्यते। अयं पदार्थः मम मास्तु इति यः तिरस्कारः क्रियते सः द्वेषः इत्युच्यते। रागः द्वेषः। औष्ण्यं मम मास्तु इति वदामः इदानीम्। औष्ण्यं भवति, औष्ण्यं मास्तु, अत एव वयं फ्यान् चालयामः। तर्हि सम्प्रति अस्माकं शैत्ये रागः, औष्ण्ये द्वेषः। रागद्वेषाभ्यामेव लौकिकव्यवहारः भवति। रागद्वेषवियुक्तैस्तु विषयान् इन्द्रियैश्चरन् आत्मवश्यैः विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। यत्र रागः द्वेषः द्वौ अपि न भवतः तत्र मनः प्रसन्नं भवति। रागः इन्टरेस्ट्, द्वेषः तिरस्कारः। आभ्यां द्वाभ्याम् एव भावाभ्याम् अस्माकं संस्कारः चालितो भवति प्रतिदिनम्। एतद् बुद्ध्या एव अस्माभिः एतत् शुभम्, एतत् अशुभम्, एतत् पापम्, एतत् अपापं, पुण्यम् इति वदामः। अयं श्रेष्ठः, अयं नीचः, रागद्वेषप्रयुक्ततया एव अयं व्यवहारः भवति। जगति शाश्वतरूपेण यत्किञ्चित् पदार्थः वा भवतु अयं दुष्टः अथवा उत्तमः, शिष्टः इति न भवति। यत्किञ्चित् पदार्थः यथा इदानीम् अस्माकं शैत्ये इच्छा भवति चेत् मध्याह्नकाले शैत्ये इच्छा भवति, शैत्यमेव सर्वदा तिष्ठतु इति न इच्छामः। अस्मदस्मत् परिस्थितिः यथा उत्पद्यते तथा तथा पुरस्तास्थितः पदार्थः इष्टः अनिष्टः इति भवति। शाश्वतरूपेण अयं पदार्थः इष्टः इति जगति नास्ति। केवलं स्नानपर्यन्तं जलम् इष्टं, स्नानसमाप्तेः परं जलं वयं वारयामः, जलं वाश् कुर्मः, तथैव अस्ति खलु। मलापगमनपर्यन्तं जलम् आवश्यकम्, परं जलं मा तिष्ठतु, जल अपगच्छतु इति वदामः। रागद्वेषाभ्यां व्यवहारः अस्ति अस्माकं। रागद्वेषौ यावत्पर्यन्तं स्तः तावत्पर्यन्तं रागद्वेषाभ्याम् अस्माभिः स्वीक्रियमाणाः तिरस्क्रियमाणाः वा पदार्थाः ये भवन्ति लौकिकाः अवश्यं। ततः एव अस्माभिः सुखं दुःखं हर्षः शोकः, हर्षशोकाभ्याम् आनन्दः रसः भिन्नः, रसः न हर्षः न शोकः। एतत् बहुभिः न ज्ञायते सामान्ये, सुखमन्यत् आनन्दः अन्यः इति न ज्ञायते। दुःखम् इति शब्दस्य अर्थः दुःस्थानि खानि इन्द्रियाणि, खं शब्दस्य इन्द्रियम् इत्यप्यर्थः, दुःस्थानि इन्द्रियाणि यस्मिन् तत्, यस्मिन् इन्द्रियाणि दुःस्थानि भवन्ति, दुर्गतानि भवन्ति, तद्दुःखम्। यस्मिन् इन्द्रियाणि शोभनानि भवन्ति, शोभनानि खानि यस्मिन् यस्मिन् तत् सुखम्। इन्द्रियाणां किञ्चित् एतत् सम्यगस्ति इति सम्यक्त्वमनुभूयते तस्य वयं सुखम् इति व्यपदिशामः।
तत् सुखं दुःखं च रागद्वेषाभ्याम् उत्पद्यते। अतः एव मनुस्मृतौ कथयति धर्मः अस्माभिः स्वीकृतः केषां धर्मः नित्यम् अद्वेषरागिभिः यः बोधितः यः आचरितः जीवने सः धर्मः अस्माभिः स्वीक्रियते। मनुः कल्पयित्वा किमपि न कृतः नित्यम् अद्वेषरागिभिः बहु सीरियस् अस्ति एतत् येषां द्वेषोऽपि नास्ति रागोऽपि नास्ति तैः यः धर्मः अनुष्ठितः आचरितः सः अस्माभिः स्वीक्रियते नित्यमद्वेषरागिभिः। रागः द्वेषः यावत्पर्यन्तम् अस्तः तावत्पर्यन्तम् आनन्दानुभवः न भवति सुखदुःखानुभवः भवेत्। सुखं न आनन्दः, दुःखं तु सर्वजन्तुभिः त्याज्यमेव अस्ति। दुःखं मे अस्तु इति वक्ता कोऽपि जन्तुः नास्ति जगति। सुखमनुसृत्य सर्वे जन्तवः प्रवृत्ताः सन्ति। सुखम् आनन्दाभासः न आनन्दः। आनन्दाभासः अस्ति एतत् सुखम् इति तु न जानन्ति सामान्याः जनाः वयं च। तस्मात् सुखार्थं प्रयतामहे। आनन्दः भिन्नः एव अस्ति, तद्भवद्भिः अग्रे ज्ञायते। दुःखम् उद्वेगजनकं, सुखम् उन्मादजनकम्। सुखस्य पृष्ठतः ये धावन्ति ते उन्मत्ताः भवन्ति। शास्त्रदृष्ट्या तथैव भवति। तस्य सम्यक् उदाहरणं, दुःखस्य उदाहरणं नावश्यकं। दुःखम् उद्वेगजनकम्, उद्वेजकं तत्। सुखं यदस्ति तत् सम्यक् इव भाति न सम्यक्। उदाहरणं, कश्चन जनः मद्यपायी भवति, मद्यपानं करोति। मद्यपानं यदा क्रियते तदा बहु सम्यक् इत्यन्ते। मद्यपानस्य उन्मादः यदा मदः वर्धितो जायते बुद्धौ तदा जगत् इदं जगत् मम साम्राज्यम् एवं किमपि स्फुरति, बहु स्फुरति। इङ्ग्लिश् भाषा स्फुरति तदा, पुनः चलत् चित्राणां डैलाग्स् बहु स्फुरति, स्फुरणशक्तिः सर्वं बहु वर्तते तदा। एषा अवस्था बहु सम्यक् इति सः अनुभवति। तस्य विस्मरणं किमपि न भवति, स्थितमेव अधिकं भवति। यत्किञ्चित् स्वल्पमस्ति तद् वर्धितं भवति। अतः मद्यपायी मत्तावस्थायां यत् कार्यं करोति तत् सर्वं सः मदापगमे सति स्मरति अवश्यं, मया इत्थं कृतम् इति स्मरति। किन्तु तथा उत्साहपूर्णं कार्यं मया कथं कृतम् इति तु न जानाति। तत् मद्यस्यैव सामर्थ्यम् इति सः अङ्गीकरोति। अस्माकं ग्रामे कश्चन अस्ति, सः अस्माभिः अत्र किम् उच्यते संस्कृते वृतिः इति उच्यते। वृतिर्नाम क्षेत्ररक्षणार्थम् अस्माभिः फेन्स् इति इङ्ग्लिश् मध्ये फेन्स्, संस्कृते वृतिः इति उच्यते। क्षेत्ररक्षणार्थम् अस्माभिः अत्र कण्टकादीनाम् एवं स्थापनं क्रियते परितः, फेन्स् इत्युच्यते इङ्ग्लिश् मध्ये। तत् बहु बृहत् कृतम् आसीत् एकस्मिन् स्थले, बहु बृहदासीत्। सः रात्रिकाले मद्यपानं कृत्वा अमार्गेण आगतवान्, तत्र मार्गः एव नास्ति। सः उच्चैः कथयति अत्र कथं मार्गः बद्धः अस्ति, वृतिः कृता अस्ति, केन कृता अस्ति वृतिः। प्रायः घण्टाद्वयं श्रमं कृत्वा वृतिं निष्कास्य कथयति। प्रातरागत्य पुनः स एव सम्यक् स्थापयति स्म, ह्यः मया एवं कृतं स्मरति स्वयं। एतावानुत्साहः, यदा मदः अपगच्छति, कश्चन
मद्यपाये डांस करोति सर्वं करो ततः परं पतति तदा तेन सौख्यमनुभूतम् इव भाति किन्तु यदा मदः अपगच्छति पुरात्रयानन्तरं कदाचित् तदा बहु क्लेशः अनुभूयते किं जातं कुत्र अहं क्षयितः उत्थाय गन्तुमपि न शक्नोति चेत् बहु क्लेशः भवति एवमेवं कण्डूति भवति एतत् एवं करोति सुखस्य परिणामः अयं सुखस्य परिणामापि दुःखमेव अयं न आनन्दः आनन्दस्य परिणामः न दुःखम् सुखमन्य दुःखमन्य सुखं दुःखञ्च रागद्वेषाभ्यां सम्भवतः जीवने रागद्वेषभावाभ्यां सम्बद्धाः पदार्थाः लौकिकाः तादृशैः पदार्थैः हर्षः शोकः वा जायते तेषाम् आनन्दः अनुभूयते आनन्दः अनुभूयते तैव अस्माकं सिद्धान्तः इदानीं प्रतिष्ठाप्यमानः अस्ति आनन्दः अनुभूयते लौकिक लौकिक आनन्दः इति तु वक्तुं शक्यते आनन्दस्तु अस्ति तदेव एषः विवृणोति तत्रैव स्वारस्यमस्ति एतदेव रससिद्धान्तस्य मर्म अस्ति लोकपदार्थाः ये सन्ति ते यदि काव्यमार्गेण उपस्थाप्यन्ते कविशब्दैरुपस्थाप्यन्ते तदा सहृदयान् सर्वेषां मनः सहृदयान् आनन्दानुभवः भवति अयम् आनन्दः रसः इत्युच्यते तत्र कथं प्रक्रिया भवति सहृदयस्य अन्तःकरणं भवति अत्र शोकसंस्कारः अस्ति पुरस्तात् किमपि शोकमयं दृश्यं चलति अत्र एतत् किञ्चित् दृश्यकाव्यमिति वयं स्वीकुर्मः नाटकम् इति वा सत्यहरिश्चन्द्रः श्मशानपालकरूपेण कार्यं कृतवान् तदा सः पत्नीं पुत्रञ्च विक्रीतवान् तस्मिन् काले तस्य साम्राज्यं नासीत् कस्मिंश्चित् दिने सर्पेण सन्दष्टः पुत्रः मृतः इति एषः न जानाति स्म तस्य हरिश्चन्द्रस्य भार्या चन्द्रमती सा पुत्रं हस्ते स्वीकृत्य आगच्छति हस्तेन स्वीकृत्य श्मशाने दहनं कर्तुम् आगच्छति श्मशाने दहनं क्रियते चेत् धनं देयमस्ति धनं दीयते चेत् दहनं करोति सः श्मशानपालकः अस्याः सविधे धनं नास्ति परत्र एषा विक्रीता अस्ति धनम् अस्याः नासीत् तस्मात् सा किं करोति स्म श्मशानपरिसरे कुत्रचित् पतितानि काष्ठानि किञ्चित् सङ्गृह्य दहनं कर्तुम् उद्युक्तवती पुत्रस्य सा माता हरिश्चन्द्रः दूरात् दृष्ट्वा गतवान् तत्र पश्यति मम एव भार्या अस्ति किन्तु अस्य रूपं सा न जानाति स्म कम्बलादिकं धृत्वा अयम् आसीत् श्मश्रु जटा अस्य आसीत् परिचयं सा न लब्धवती एषः जातवान् यत् सा मम भार्या एव अस्ति मृतः अयं मम पुत्रः अस्ति किन्तु हरिश्चन्द्रः सत्यनिष्ठः अस्ति दहनार्थम् अवकाशं न दत्तवान् धनं ददातु एतावत् धनं ददातु तर्हि अहं दहनार्थम् अवकाशं ददामि हरिश्चन्द्रस्य अन्तरङ्गे महत् दुःखमुत्पन्नमस्ति किन्तु न प्रकटयति
ईदृशः कश्चन प्रसङ्गः नाटके दृश्यमानः अस्ति। यदा जनाः तत् पश्यन्ति तदा अत्र उदितः यः शोकभावः अस्य रागः द्वेषः द्वयमपि न भवति। अस्माकं चित्ते उत्पद्यमानाः भावाः लोकजीवने भयं शोकः हासः आसक्तिः यः कश्चन भावः भवतु अयं रागद्वेषाभ्यां सम्पुटितः कवर्ड् आवृतः भवति। अत एव ममता सम्बन्धः भवति अयं मदीयः अयं मदीयः न इति वा। यत्किञ्चित् कल्प्यते चेदपि सम्बन्धः एव अयं पदार्थः मम इति उच्यते चेत् रज्जरज्जकभावसम्बन्धः रागः तत्र सम्बन्धरूपेण अयं मम पदार्थः न भवति इति उच्चारयति चेदपि द्वेष्यद्वेष्यकभावसम्बन्धः सम्बन्धस्तु उभयथा सम्भवति। यदा सम्बन्धः तिष्ठति तदा सुखं वा दुःखं वा भवति। कश्चन मत्सम्बद्धः पदार्थः नास्ति तत् मम गृहे स्थाप्यते केनचित् तस्य किञ्चित् बृहत् किमुच्यते गोड्रेज् किमपि अस्ति तद् आनीय मम गृहे स्थापितं मम पदार्थे एव न भवति तेन मम क्लेशः किमर्थं वृथा स्थापितवान् मम क्लेशः भवति। किञ्चिद्दिनपर्यन्तं सोढुं शक्यं शाश्वतं सोढुं न शक्नुमः द्वेषः भवति। अस्माकं सर्वोऽपि भावः रागेण वा द्वेषेण वा आवृतः जगत् अत एव अस्माकं लोकजीवने ये भावाः उत्पद्यन्ते ते लौकिकाः लोकसम्बद्धाः लोकसङ्घः तत्र अस्ति। यदा वयं सङ्गं त्यक्त्वा पश्यामः तदा पदार्थः आनन्दाय भवति। यथा ह्यः मया उक्तं चन्द्रः यदा अस्माभिः वीक्ष्यते तदा चन्द्रः परकीयपदार्थः इति बुद्धिर्भवति वा। पदार्थः अयं मम नास्ति परकीयः अयम् इति न भवति। भवान् कुत्रचित् कार्यानं पश्यतु कस्य भवति एतत् सम्बन्धप्रज्ञा उत्पद्यते चेदिति। चन्द्रस्य वीक्षणं यदा भवति न भवति परस्य इत्यपि न भवति तर्हि मम इति अस्ति वा मम इत्यपि नास्ति परस्य न परस्येति ममेति न ममेति च अयमेव अग्रे कथयिष्यति। परस्य इत्यपि ग्रहणं न भवति मम इत्यपि ग्रहणं न भवति परस्य न इत्यपि ग्रहणं न भवति मम न इत्यपि ग्रहणं न भवति। चतुष्कोटिवर्जितम् इति बौद्धाय उक्तवन्तः तदेव अत्र भवति माध्यमिकाः उक्तवन्तः। परस्य न परस्येति ममेति न ममेति च भवति वा तथा बुद्धिः मनसि न भवति। चन्द्रं पश्यन्तः वयम् अयं परस्य अस्ति इत्यपि न गृह्णीम अयं परस्य न न न परस्य न भवति अयम् इत्यपि न गृह्णीम अयं मम भवति इत्यपि न गृह्णीमः अयं मम तु न भवति इत्यपि न गृह्णीमः। एवं चतुष्कोटिवर्जितः भावः यदा भवति तदा फ्रीनेस् अन्तःकरणे सङ्गत्यागः भवति सङ्गः सम्बन्धः अटेच्मेण्ट् तदा किं भवति यः अयम् आत्मा अस्ति अयम् आत्मा आत्मना प्रकाशितः भवति
भावः अर्थात् अन्तःकरणम् अस्माकम् आत्मना प्रकाशितं भवति। एवम् आत्मा मध्ये रागद्वेषरूप रागद्वेषरूप कवर् भवति, अत्र अन्तःकरणं मनः, मनसः रागरूपावरणमस्ति चेत् फीलिङ्ग् भिन्नं, द्वेषरूपावरणमस्ति चेत् फीलिङ्ग् भिन्नम्। आवरणं यादृशं तथा फीलिङ्ग्। आत्मना मनः प्रकाशितं भवति। प्रकाशितं भवति इत्यस्य अर्थः मनः स्पन्दयुक्तं भवति, एक्टिव् भवति। मनसः एक्टिविटि आत्मप्रभावात् एव। आत्मनः स्वरूपं किम्? आनन्दः। ओरिजिनल् रूपं तस्य। यदा अत्र रागरूप आवरणं भवति तदा मनसि उत्पद्यमानः रागरूपेण अनुभूयते, सुखरूपेण अनुभूयते। आवरणं यदा द्वेषरूपेण तिष्ठति मनसि उद्वेगरूपेण अनुभूयते। पदार्थः पुरस्तादस्ति। एनं पदार्थं दृष्ट्वा तत्र आवरणं यादृशम्, आवरणम् उपाधिः, आवरणं यादृशं तथा मनः तस्य स्पन्दनं प्राप्नोति, पदार्थस्य स्पन्दनं। किन्तु कविवर्णितपदार्थः यः काव्यमार्गेण उपस्थाप्यते तदा चन्द्रवीक्षणवत् चन्द्रदर्शनवत् किं भवति? आवरणं क्षणम् अपगतं भवति। पश्यन्तु मनसः ज्ञानसामर्थ्यम् आत्मतः एव लभ्यते। मनः यत्किञ्चित् गृह्णाति चेत् आत्मबलादेव, आत्मनः प्रकाशः प्रतिक्षणमस्ति। किन्तु आवरणं यादृशं तथा अत्र प्रभावः दृश्यते। यथा अस्माभिः ग्रीन् ग्लास् पुरस्तात् गृहीत्वा टार्च् अत्र वयं कुर्मः चेत् अत्र ग्रीन् लैट् पुरस्तात् गच्छति। अत्र रेड् ग्लास् स्थापयामश्चेत् पुरस्तात् गतः प्रकाशः रेड् भवति। टार्च् मध्ये तथा नासीत् भेदः। एवमेव आत्मनः तथा भेदः न भवति। उपाधेः भेदात् अत्र अनुभवस्य भेदः। यदा आवरणम् अपगतं भवति, अवगतं भवति तदा आत्मनः डिरेक्ट् प्रकाशः। तस्य पूर्वस्मिन् वर्षे भवन्तः दृष्टवन्तः, एकः मेघः भवति एव, अत्र सूर्यः भवति, अस्तं गच्छन् सूर्यः, अत्र पर्वताः अस्ति, पर्वतं वयम् इदानीं जे सि बि स्वीकृत्य कर्तयामः। इदानीम् अयं मेघः रमणीयः इत्यनुभूयते। पूर्वम् एतावत्पर्यन्तं यदा पर्वतः आसीत् तदा किमपि नासीत्, तत्र कालमेघः दृष्टः। पुनः यदा अस्माभिः जे सि बि द्वारा अस्य निष्कासनं कृतं तदा अयं रमणीयः सुवर्णमयः दृश्यते, सुवर्णमयः। सुवर्णवर्णः कस्य भवतां दृष्ट्या? सुवर्णवर्णः कस्य? सूर्यस्य। करेक्ट्, अत्रैव अस्ति वर्णः। सूर्यः
सुवर्ण वर्ण मेघस्य न मेघे दृश्यते वर्णस्य मूलम सूर्य सेम कॉन्सेप्ट पुरस्तात् यह पदार्थ अस्ति अयम पदार्थ उद्बोधक सामग्री प्रचोदक पदार्थ इति वयम् वदामः पदार्थानुगुण्येन अत्र अन्तःकरणे भावः उत्पन्नः अस्ति अयम् भावः यदा आवरणभङ्गः भवति तदा अयम् भावः एतेन डैरेक्ट् प्रकाशितो भवति आत्मनः प्रकाशः डैरेक्ट् भवति यथा अयम् प्रकाशः अत्र भवति अयम् आनन्दः इत्यस्मादनुभूयते सुखं वा तत् शोभनानि खानि न भवत्यत्र अयम् आनन्दः इदानीं पार्थक्यं जानन्तु किं सुखं किं दुःखं कः आनन्दः किमर्थमेवम् अङ्गीक्रियते एवम् अङ्गीकारं विना मार्गान्तरं भवान् दर्शयतु हिमालयं गत्वा आगच्छतु लभ्यते वा पश्यतु यदा करुणरसः अत्र प्रदर्श्यते करुणमयशोकमयदृश्यं प्रदर्श्यते तदा यादृशं दृश्यं तादृशभावजागरणं स्यात् अन्तःकरणे द्रष्टुः तदा चन्द्रवीक्षणादिवत् यदा आवरणं न भवति क्षणमेव तत् एकस्मिन् क्षणे तद्भवति दीर्घकालपर्यन्तम् अतिष्ठति तदा स्ट्रेट् प्रकाशः यः लभ्यते तेन एकस्मिन् क्षणे आनन्दः भवति किन्तु यः द्रष्टा भवति तस्य दृष्ट्या सः दृश्यं वीक्षमाणः अस्ति सः दृश्यात् आनन्दः लब्धः इति बाह्यदृष्ट्या कल्पयति ओ दृश्यादयम् आनन्दः लब्धः स्व आत्मतः एव आनन्दः लभ्यमानः अस्ति अन्तःकरणे आनन्दः वायुवत् एवं प्रविशति चेत् दृश्यादानन्दः आगतः इति वक्तुं शक्यम् आनन्दः वायुवत् आगच्छति चेत् एवं तु नास्ति आनन्दस्य मूलं स्थानं किं गच्छामश्चेत् समीचीनगन्धः परिमलः लभ्यमानः अस्ति चेत् गन्धस्य मूलं भवेत् किमपि पुष्पं किञ्चित् पुष्पं किमपि विना स्वयं गन्धः न भवति आत्मना स्वरूपम् आनन्दः आनन्दो ब्रह्मेति व्यजाना आनन्दं ब्रह्म रसो वै सः रसगृह्येवायं लब्ध्वानन्दी भवति को ह्येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् तैत्तिरीयोपनिषदे उक्तं रसो वै सः एवम् आत्मा एव रसः इत्युच्यते रसं लब्ध्वा आनन्दी भवति रसं ह्येवायं लब्ध्वानन्दी भवति ब्यूटिफुल् अस्ति यः भावः अस्ति अत्र अयं भावः आत्मतः साक्षात् दीपितो भवति आवरणभङ्गे प्राप्ते आवरणभङ्गः केषां भवति सहृदयानां भवति सहृदयानां किमर्थं तद्भवति तेषां सत्त्वोद्रेकः भवति रजस्तमोभ्याम् अस्पृष्टं मनःसत्त्वमिमोच्यते सत्त्वगुणस्य किं कार्यं प्रकाशनं कार्यम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकमनामयं सुखसम्बन्धे सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानगा सत्त्वगुणं विना तद् न भवति
सत्वोद्रेक यदा भवति चिड़ति आनंद सत्वोद्रेक यदा जाता तदा आवरणभंगा तस्मिन् क्षणे भवति पुनः आवरण सिद्ध्यति क्षणे भवति आवरण सिद्ध्यति क्षणानुभवः एव अस्माकं तावन्तम् आनन्दं जनयति अन्तःकरणे बहु स्पष्टमस्ति खलु अन्यथा एवं यदि नाङ्गीक्रियते यदि कोलाहलः क्रियते तर्हि तत्र शोक शोकजनकदृश्यता करुणरसानुभवः कथम् इति वक्तव्यम् अनुभवसिद्धः अयमंश तत्र शोकभावः अस्ति अयं भावः यदि आवरणभङ्गपूर्वकम् अनुभूयते तर्हि रस एव किमर्थम् आत्मप्रकाशः डैरेक्ट् भवति तर्हि तत्र शोकभावं सुमधुरीकृतवान् आत्मप्रकाशः आत्मप्रकाशस्य साक्षात् स्पर्शः यस्य कस्यचिद्वा भवतु सः आनन्दमयो भवति सः शोकस्थायिभावः भवतु जुगुप्साभावः भवतु रतिभावः यः कोऽपि भावः अत एव अत्र लौकिकसम्बन्धमालिन्यं नास्ति यत्र सम्बन्धः तिष्ठति तदा धर्मशास्त्रानुगुण्येन तत्र आचारः कर्तव्यः भवति यथा जीवने जीवने सम्बन्धः अस्ति अस्माकं सम्बन्धः अस्ति इति कारणादेव अयं पदार्थः परस्य भवति एषा स्त्री अन्यस्य भार्या अस्ति इति भवति यदा सम्बन्धाः एव उच्छिन्ना भवन्ति तदा परस्य भार्या मम भार्या भवति मा भवति इत्यादि आचारः न भवति सम्बन्धः अस्ति चेदेव धर्मशास्त्राचारः अत एव महापुरुषाणां धर्मशास्त्रस्य नियमः न भवति तेषां सम्बन्धग्रन्थिः नास्ति भिद्यते हृदये ग्रन्थिः हृदयं सम्बन्धसङ्केतं सङ्केतं भिद्यते हृदयग्रन्थिः तस्य एषा मम भार्या एषः मम भ्राता एषः मम पिता इति बुद्धिर्नास्ति अहं ब्रह्मास्मि तस्य यत्किञ्चित् वा भवतु न क्षति यस्य सम्बन्धः स्थितः तस्य धर्मशास्त्रानुगुण्येन जीवनं कर्तव्यं भवति एवं कर्तव्यम् एवं न कर्तव्यम् इति विधिः प्रतिषेधः बद्धानां मुक्तानां विधिः न प्रतिषेधः कुत्रापि क्षणम् अन्तःकरणे अस्माकं भावस्य सम्बन्धानां मुक्तिः भवति अत एव ईदृशमार्गेण अस्माभिः शृङ्गाराद्यनुभवः अपि प्राप्तुं शक्यः तत्र परस्त्री इत्यादि बुद्धिः न भवति अत्यन्तं क्यूर् अस्ति एतत् भवद्भिः वेदान्ततत्त्वं किञ्चित् ज्ञायते चेत् एतद् बहु अद्भुतं वेदान्तस्य तत्त्वं किञ्चित् न ज्ञायते चेत् तावत् स्वारस्यं न ज्ञायते एतदद्भुतं कैश्चित् उच्यते अलङ्कारशास्त्रे शृङ्गाररसात् पठितुमेव न शक्यते इति केचन कथयन्ति ते अनभिज्ञा रसं न जानन्ति बहवः अलङ्कारशास्त्रद्वेषिणः अपि अत्र मया दृष्टाः ते वस्तुतः अज्ञत्वात् करुणास्थानानि इति अहं चिन्तयामि बहु अज्ञानं तेषामस्ति बहु अज्ञानमस्ति यदि भवद्भिः रतिभावः अत्र सम्बन्धमुक्तिपूर्वकम् अनुभूयते का क्षति हे विकृतिः चित्ते उत्पद्यते तथा वदति वा तर्हि भवान् करुणानुभवं कथं करोति स्वामीजी अमेरिकादेशे
मुमुक्षया स्थितः कुत्रचित् आश्रयः अपि न लब्धः सः तं वृत्तान्तं शोधमिच्छन्ति ये किं जातं किं जातं पुनः पुनः शृणोति स्वामीनः या दुर्गतिः अस्ति सा दुर्गतिः तव किमर्थम् आनन्दं जनयति दुर्गतिः न श्रोतव्या मया विकृतिः स्यात् चित्ते इति कुतः भवान् न चिन्तयति अरे कूष्माण्डवल्ली नास्ति अस्माकं शिरसि मस्तिष्कमेव अस्ति अलङ्कारिकाणां शिरसि मस्तिष्कमेव अस्ति कूष्माण्डवल्ली नास्ति यत्किञ्चित् प्रतिपादयितुम् अत्र पश्यतु रतिः न स्वीक्रियते शृङ्गारः भवति शोकः स्वीक्रियते अवगच्छतु प्रथमं मुखप्रक्षालनं करोतु दन्तधावनपूर्वकम् अन्यथा दुर्गन्धः न गच्छेत् दुष्टसिद्धान्तोच्चारेण मुखं कलुषितं भवति शोकः स्वीक्रियते भवता रतिः न स्वीक्रियते भवतः तर्हि मया रतिः स्वीकर्तुं न शक्या इति चेत् भवान् शृङ्गाराधिकारी न भवति एतत् स्वीकरोतु ममापि तथैव अस्ति मम फैटिङ्ग् वीररस न रौद्ररसः इष्टः न भवति फैटिङ्ग् चलच्चित्रम् अहं न पश्यामि मम प्रकृतिः तथा नास्ति अहं तन्न पश्यामि रौद्ररस एव सम्यक् नास्ति इति मया न उच्यते अस्पृश्यः अयं रसः किन्तु अत्र केचन मया दृष्टा शृङ्गारम् अस्पृश्यं मन्यन्ते इति करुणास्थानानि इति अहं चिन्तयामि तावदपि न जानन्ति ओ न जानन्ति इति करुणास्थानानि शृङ्गाराधिकारी भवान् नास्ति तस्मात् शृङ्गारं भवान् न आक्षिपति आक्षेपं मा करोतु तत्र यत्किञ्चित् गृहं भवति तत् गृहे क्रिकेट् बाल् भवति बेट् भवति तत्र द्वित्राः बालकाः सन्ति द्वित्राः ज्येष्ठाः सन्ति कश्चन वृद्धः अस्ति कोऽपि जेण्ट्लमेन् प्रविष्टवान् जेण्ट्लमेनं मन्यः न जेण्ट्लमेन् प्रविष्टः प्रविश्य तत् सर्वं जेण्ट्लमेन् खलु सर्वम् उन्नतं चिन्त्यते बेट् बाल् दृष्टवान् एतत् किमर्थं भोः गृहे डस्ट् भवति एतत् निष्कासयतु एतत् बहु बालिशमस्ति इति उपदिष्टवान् आगत्य तदा अन्यः उक्तवान् चतुरः उक्तवान् न न एतेन कन्दुकेन एतत् दण्डेन अथवा बेट् द्वारा एव अत्र गृहस्थाः पुत्राः शिशवः बाल्यकालिकबुद्धिपरिपाकं प्राप्नुवन्ति तस्मात् बालकाः कन्दुकाधिकारिणः सन्ति न भवान् तस्मात् भवान् मुखं मा उद्घाटयतु भवान् न कन्दुकाधिकारी अत्र भाषणं मा करोतु अधिकारप्रज्ञा यदा भवति तदा आक्षेपबुद्धिः दरिद्राति आक्षेपबुद्धिः बुद्धिः अपगच्छति अधिकारप्रज्ञा यावत्पर्यन्तं न भवति यः यत् कर्तुं यः अधिकारी इति ज्ञानं यावत्पर्यन्तं न भवति तावत्पर्यन्तम् आक्षेपबुद्धिः न क्षेप सर्वत्र आक्षेप एतत् किमर्थं कुत्सितबुद्धिः भवति ओ बालकः बाल्यकालिकपाकं कन्दुकतः एव प्राप्नोति आवश्यकमस्ति तर्हि यः कन्दुकं नैच्छति सः कन्दुकाधिकारी न भवति तर्हि जगति कन्दुकः मा तिष्ठेत् इति त्वया न वक्तव्यं भवतः शृङ्गारः न इष्टः शान्तं स्वीकरोतु अरे भवान्
वेदे कर्मकांड त्यक्त्वा ज्ञानकांडं स्वीकृतवान् स एव न्यायः अत्र आश्रयता शृंगारं त्यजतु शान्तं स्वीकरोतु। अलङ्कारशास्त्रमेव मास्तु इति प्रतिपादयन्तः एवमिदानीम् अस्माभिः आहन्यन्ते। अलङ्कारशास्त्रं न सम्यक्, अलङ्कारशास्त्रस्य यमे न भवेत्। असिद्धान्तज्ञा यत्किमपि भाषन् यस्य नियमेव न ज्ञायते सः बैक्यानं कथञ्चित् चालयेत्। नियमेव न ज्ञायते, बैक्यानस्य चालनं येन न ज्ञायते सः परं क्लच् दृढं गृह्णाति, एक्सिलेटर् बहु करोति, पुनः एक्सिलेटर् न्यूनं भवति, पुनः गेर् स्थापयितुम् इच्छति, बन्द् भवति। बैक्यानमस्ति तत् एनं तर्जयति, अरे मूर्ख मां चालयितुं भवान् न जानाति। मम क्लेशः भवति, भवतः वेट् कियदस्ति? 80 किलो, थू अवरोहतु प्रथमम्।